नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। ओम शन्नो मित्रश्यं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः। नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम्। ओम शान्तिः शान्तिः शान्तिः। ओम सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शान्तिः शान्तिः शान्तिः। यस्माज्जातं जगत्सर्वं यस्मिन्नेव प्रलीयते येनेदं धार्यते चैव तस्मै ज्ञानात्मने नमः। श्रीगुरुभ्यो नमः। इदानीं पञ्चमः अनुवाकः आरब्धः अस्ति। अत्र इदानीं विज्ञानमयस्य कोशस्य विवरणं क्रियमाणमस्ति। अनन्तरं विज्ञानमये आत्मदृष्टिः कर्तव्या इति तत् बोधयित्वा ततः परं तत्र आनन्दमयस्य आरम्भः क्रियते। तत्र वयम् इदानीं विज्ञानं यज्ञं तनुते कर्माणि तनुतेऽपि च विज्ञानं देवाः सर्वे ब्रह्मज्येष्ठमुपासते इति तावत्पर्यन्तम् अधिगतवन्तः। विज्ञानमेव यज्ञं तनुते। तत्र विज्ञानं नाम वेदार्थविषयः निश्चयः इति उक्तम्। अनेनैव निश्चयात्मकज्ञानेन तत्र कर्मादिकम् अनुष्ठीयते। अतः विज्ञानम् इत्युक्ते अत्र विज्ञानमयः इत्येव अर्थः। तथा च विज्ञानेन बुद्ध्या एव इदं सर्वं निर्वर्त्यते इत्यतः विज्ञानं यज्ञं तनुते इत्युक्तम्। अनन्तरं विज्ञानस्य कर्तृत्वम् अत्र साक्षादुक्तं तद् गौणम् इत्युक्तम्। अनन्तरं कर्माणि तनुतेऽपि च इत्यनेन लौकिककर्माणि अपि विज्ञानेनैव निर्वर्त्यन्ते इत्यपि प्रतिपादितम्। तादृशं यद्विज्ञानं तद् विज्ञानं देवाः सर्वे ब्रह्म ज्येष्ठम् उपासते इत्युक्तम्। अर्थात् देवाः इन्द्रादयः ज्येष्ठं प्रथमजत्वात् सर्वप्रवृत्तीनां वा तत्पूर्वकत्वात् प्रथमजं विज्ञानं ब्रह्म उपासते। इदमेव विज्ञानं ज्येष्ठमिति उपासते इत्युक्ते अत्र विज्ञानशब्देन तत्र समष्टि हिरण्यगर्भः नाम समष्टिस्थूलशरीराभिमानी उच्यते। अतः तस्य प्राथम्यं ज्येष्ठम् इति देवाः उपासनां कृतवन्तः इत्यर्थः। प्रथमजत्वात् सर्वप्रवृत्तीनां हिरण्यगर्भ एव सर्वप्रवृत्तीनां सृष्ट्यादौ सः सृष्टः ततः परमेव अन्यत् सर्वं सृष्टमित्यतः अन्येषां सर्वेषामपि अपेक्षया हिरण्यगर्भस्य तत्पूर्वकत्वम्। अतः प्रथमजत्वं तत्पूर्वकत्वम् अन्येषाम् अतः ज्येष्ठम् इति उपासते। ज्येष्ठं प्रथमजत्वात् सर्वप्रवृत्तीनां वा तत्पूर्वकत्वात् प्रथमजं विज्ञानं ब्रह्म उपासते ध्यायन्ति। तस्मिन् विज्ञानमये ब्रह्मणि अभिमानं कृत्वा उपासते इत्यर्थः इति तावत्पर्यन्तं जातम्। तस्मात् कुर्वन्ति इत्यस्य अत्र कृतवन्तः इत्यर्थः। पूर्वं यदा तेषां कर्मसु अधिकारः आसीत् तदानीं तत्र देवतादीनां कर्मसु अधिकारः न भवति,
किञ्च मनुष्याणामेव भवति, तर्हि मनुष्यावस्थायां भूत्वा ते कर्म अनुष्ठितवन्तः विज्ञानपूर्वकम्, अत एव इदानीं ते देवादिशरीरभाजः वर्तन्ते। तथा च देवादिशरीरं किमर्थं प्राप्यते इत्युक्ते तत्र ज्योतिष्टोमादि कर्माणि यदा अनुष्ठीयन्ते तदानीं तत्फलत्वेन स्वर्गः प्राप्यते। इदानीं देवादिशरीरं प्राप्तम्, अतः तत्पूर्वं तैः एवं रूपेण उपासनादिकं कृतमासीत् इत्यर्थः। तस्मात् ते महतो ब्रह्मणः उपासनात् ज्ञानैश्वर्यवन्तो भवन्ति। कुतः तेषां देवत्वं दिव्यत्वं कथम् इति चेत् दिव्यत्वं तु ज्ञान ऐश्वर्यवत्वादेव। इदं दिव्यत्वकारणीभूतं यज्ञानम् ऐश्वर्यं च तत् महतः ब्रह्मणः उपासनादेव प्राप्तं वर्तते। अतः तस्मात् ते महतः ब्रह्मणः उपासनात् ज्ञानैश्वर्यवन्तो भवन्ति। तच्च विज्ञानं ब्रह्म चेत् यदि वेद विजानाति न केवलं वेदैव तस्मात् ब्रह्मणश्चेत् न प्रमाद्यति इति तत्र वस्तुतः फुल् स्टाप् अस्ति, तथापि कामार्थः अर्थस्तु तथा भवेत्। इत्युक्ते वाक्यं न पूर्णं जातं, तत्र मन्त्रे जातमस्ति। मन्त्रः कथमस्ति? विज्ञानं ब्रह्म चेद्वेद तस्माच्चेन्न प्रमाद्यति इत्युक्त्वा तस्य फलमुच्यते शरीरे पाप्मनो हित्वा सर्वान् कामान् समश्नुत इति तस्य फलमुच्यते। तर्हि शरीरे एव पाप्मनः हित्वा त्यक्त्वा सर्वान् कामान् समश्नुते अयम् उपासकः। कदा? यदि चेद्वेद इत्यस्ति। चेद्वेद, वेद चेत् इत्यर्थः, जानाति चेत्। किं जानाति चेत्? विज्ञानं ब्रह्म इति जानाति चेत् इत्यर्थः। अत्र चेदिति कुतः? यतः अस्य दौर्लभ्यमुच्यते, अस्याः उपासनायाः। नाम प्रकृतविज्ञानमयोपासना या वर्तते तस्याः यद्यपि कथञ्चित् तस्याम् उपासनायाम् अधिकारी प्रवृत्तश्चेदपि प्रमादः तत्र भवितुमर्हति, प्रमादः अवश्यमेव तत्र भवितुमर्हति इति कृत्वा तस्य दौर्लभ्यसूचनाय चेदित्युक्तम्। यथा अस्माभिरुच्यते यदि कश्चन जगति तादृशः अस्ति चेत्, तादृशः नाम सर्वदा यः सत्यभाषी वर्तते तादृशः यदि अस्ति चेत् तदाश्चर्यकरम् इत्यत्र चेत् इत्युच्यते। चेत् नाम कोऽर्थः? तादृश अत्यन्तं दुर्लभः इत्यर्थः। नाम तत्र संशयः, तद् भवति वा न वा इति संशयः। तथा वैरल्यं तद्वदत्रापि किमुच्यते? चेदिति द्विवारं पठितमस्ति। विज्ञानं ब्रह्म चेत् वेद तस्मात् चेत् न प्रमाद्यति इत्यर्थः। अतः प्रथमं किमस्ति? विज्ञानं ब्रह्म इति वेद चेत् इत्यर्थः। अतः तत्र दौर्लभ्यं सूच्यते। यदि ब्रह्म विज्ञानमिति उपासते अनन्तरं ततः परं किं? तस्माच्चेन्न प्रमाद्यति, अर्थात् तच्च विज्ञानं ब्रह्म चेत् यदि वेद विजानाति न केवलं वेद अपि तु तस्मात् ब्रह्मणश्चेन्न प्रमाद्यति, अर्थात् तस्मात् नाम पूर्वोक्त विज्ञानमय रूप ब्रह्मणः यदि न प्रमाद्यति चेत्, न प्रमाद्यति चेत् इत्युक्ते प्रमदनं यदि न करोति, प्रमादं यदि न करोति इत्यर्थः। किमर्थम् एवमुच्यते? यतः बाह्येषु अनात्मस्वात्मभावितत्वात् प्राप्तं विज्ञानमये ब्रह्मणि आत्मभावनायाः प्रमदनं तन्निवृत्त्यर्थमुच्यते तस्मात् चेन्न प्रमाद्यति इति। किमर्थं तत्र मन्त्रे द्विवारं चेत् प्रयुक्तम् इति चेत् दौर्लभ्यसूचनाय इति एकम् उक्तम्। अवश्यमेव प्रमादः तत्र भवितुमर्हति इति सूचनाय। प्रमादः कीदृशः? अत्र प्रमादस्तु इदानीं सर्वेषामपि पूर्वोक्तकोशाः ये वर्तन्ते, अन्नमयकोशः, प्राणमयकोशः, मनोमयकोशश्च, एतेषु कोशेषु स्वाभाविकतया आत्मत्वबुद्धिर्वर्तते। इदानीं तावत् तन्निवारणं कृत्वा तन्निषिध्य विज्ञानमयकोशे आत्मत्वध्यानं कर्तव्यम् इत्युच्यते। तथा च आत्मत्वबुद्धिविज्ञानमये स्थापनम् अत्यन्तं दुश्शकम्। यतः
अन्नमयकोशे तु स्वभावतः एव सर्वेषाम् आत्मत्वबुद्धिरस्ति। अनन्तरं तन्निवार्य सः प्राणमयकोशे ध्यानं कृतवान्, ततः परं मनोमयकोशे ध्यानं कृतवान्। इदानीं वासनाः सन्ति तस्य, तथा च किं जातं, संस्काराः वर्तन्ते पूर्वोक्त उपासनानां। तादृशसंस्कारविशिष्टः भूत्वा सः इदानीं विज्ञानमये स्वमनः स्थापयति यदा, तदानीं ते संस्काराः पूर्वोक्तकोशेष्वेव नयन्ति। अतः यदा विज्ञानमयकोशस्य ब्रह्मरूपत्वेन तेन उपासना क्रियते, तदानीम् अन्यकोश विषयकसंस्कारैः सः आकृष्टो भवति। अतः अवश्यमेव अन्यकोशेषु आत्मत्वबुद्धिर्कदाचित् जागरिता स्यात् इति कृत्वा तस्य तादृश प्रमादस्य, तदेव प्रमादः, विज्ञानमयकोशं त्यक्त्वा पूर्वोक्तकोशेषु आत्मत्वबुद्धिस्थापनमेव अत्र प्रमादः। तादृशप्रमादस्य अवसरस्य बाहुल्यम् अस्ति अत्र इति कृत्वा चेत् इति शब्दः द्विवारं प्रकटितः। तथा च विज्ञानमयापेक्षया बाह्याः ये वर्तन्ते, तदेव तत्र भाष्यकारैः विव्रियते कथं प्रमादस्य अवसरः वर्तते इति। बाह्येषु नामकोऽर्थः, विज्ञानमयकोशापेक्षया बहिर्वर्तमानेषु तेषु मनोमय प्राणमय अन्नमय कोशेषु इत्यर्थः। तेषामपि पूर्वम् आत्मत्वेन भावना कृता वर्तते अनेन इति कृत्वा तद्विषयकसंस्कारः अन्तःकरणे वर्तते। अतः बाह्येष्वेव अनात्मसु आत्मभावितत्वात् प्राप्तं विज्ञानमये ब्रह्मणि आत्मभावनायाः प्रमदनम्। अतः इदानीम् इतोपि दुश्शकं जातमस्ति विज्ञानमयकोशे मनसः स्थापनम्। अतः तत्र प्रमदनस्य अवसरः वर्तते इत्यर्थः। तथा च आत्मभावनायाः, अनात्मनि आत्मभावनायाः प्रमदनं, विज्ञानमये ब्रह्मणि आत्मभावनायाः सकाशात् प्रमदनं नाम पूर्वकोशेषु आत्मत्वबुद्धिः इत्यर्थः, तस्य अवसरो वर्तते। अतः किम् इति चेत् तन्निवृत्त्यर्थम् इत्युक्ते तादृश प्रमादनिवृत्त्यर्थम् उच्यते तस्मात् चेन्न प्रमाद्यति इति। अर्थात् तन्निवृत्त्यर्थम् उच्यते तस्मात् चेन्न प्रमाद्यति, तस्मात् प्रमादं यदि न करोति न प्रमाद्यति इत्युक्ते प्रमादं यदि न करोति इति चेत् शब्दः द्विवारम् उक्तः। अनन्तरम् अन्नमयादिषु आत्मभावं हित्वा, तर्हि इदानीं तस्य फलं किम् इति इदानीं वक्तव्यम्। कस्य फलं? प्रमादरहिततया विज्ञानमये ब्रह्मणि यः ब्रह्मभावविशिष्टतया तस्य विज्ञानमयस्य ब्रह्मत्वम् उपास्ते तस्य फलम् इत्यर्थः। तस्य फलं किं? मन्त्रे उच्यते शरीरे पाप्मनो हित्वा सर्वान् कामान् समश्नुत इति। शरीरे पाप्मनो हित्वा तस्य विवरणं क्रियते अन्नादिमयादिषु आत्मभावं हित्वा। शरीरे नाम अन्नमय प्राणमय मनोमय शरीरेषु। इदानीं मनोमयशरीरपर्यन्तम् उक्तमस्ति, विज्ञानमयस्य चलति, अतः अन्नमयादि मनोमयपर्यन्तं यानि शरीराणि सन्ति तेषु अन्नमयादिषु आत्मभावं हित्वा आत्मत्वभावं परित्यज्य केवले विज्ञानमये ब्रह्मणि आत्मत्वं भावयन् आस्ते चेदित्यर्थः। केवले विज्ञानमये ब्रह्मणि, केवलम् इदानीं प्रकृतकोशः यः वर्तते तस्मिन्नेव कोशे इत्यर्थः। प्रकृते विज्ञानमये ब्रह्मणि आत्मत्वं भावयन्, तदेव आत्मा इति उपासनां कुर्वन् आस्ते चेत्, यदि सः तिष्ठति चेत् ततः किं स्यात्? शरीरे पाप्मनो हित्वा इति फलमुच्यते। इदानीं शरीरे पाप्मनो हित्वा, शरीराभिमानि निमित्ता हि सर्वे पाप्मानः तेषाञ्च विज्ञानमये ब्रह्मणि आत्माभिमानात् निमित्तापाये हानमुपपद्यते। अर्थात् शरीरे एव पाप्मानं सः त्यजति, पाप्मानं त्यजति इत्यर्थः। शरीरे पाप्मनो हित्वा त्यक्त्वा इत्यर्थः। कथं? शरीराभिमाननिमित्ता हि सर्वे पाप्मानः। किमर्थं पापकर्म क्रियते इति चेत् शरीरे आत्मत्वबुद्धिरेव तस्य कारणम्। तथा च तत्र दुःखजन्मप्रवृत्तिदोषमिथ्याज्ञानानाम् उत्तरोत्तरापाये तदनन्तरापायादपवर्गः
इत्यत्रापि एतदेव प्रतिपाद्यते तत्र गौतमसूत्रमिदं तथा च दुःख जन्म प्रवृत्ति दोष मिथ्याज्ञानस्यैव दोषं प्रति कारणत्वं दोषाणां प्रवृत्तिं प्रति कारणत्वं प्रवृत्तीनां जन्म प्रति कारणत्वं जन्मनः दुःखं प्रति कारणत्वम् इत्येवं पाप्मानं प्रति तत्र शरीरे आत्मत्वबुद्धिरेव कारणमस्ति अतः शरीराभिमाननिमित्ता हि सर्वे पाप्मानः तेषां च विज्ञानमये ब्रह्मणि आत्माभिमानात् निमित्तापाये अर्थात् तेषां च विज्ञानमये ब्रह्मणि इदानीम् अन्नमयादिमनोमयपर्यन्तं ये कोशाः सन्ति तेषु कोशेषु आत्मतत्त्वबुद्धिं हित्वा त्यक्त्वा विज्ञानमये ब्रह्मणि यदा सः अभिमानं प्राप्नोति तदानीं निमित्तापाये हानम् उपपद्यते तदानीं तेषु कोशेषु तस्य आत्मत्वबुद्धिः न भवति इति कृत्वा प्रमादरूपपाप्मा अपि न भवति तथा च शरीरे एव पाप्मनो हित्वा अन्नमयादि मनोमयपर्यन्तम् आत्मत्वबुद्ध्या यानि पापानि भवन्ति स्म तानि इदानीं न भवन्ति यतः सः इदानीं विज्ञानमयं गृहीतवान् अस्ति विज्ञानमयकोशमेव ब्रह्मत्वेन चिन्तयति इति कृत्वा शरीरे पाप्मनो हित्वा पापकारणमेव इदानीं नास्ति पापकारणं किमासीत् अन्नमयादि आरभ्य मनोमयपर्यन्तं शरीरे यानि शरीराणि सन्ति कोशाः सन्ति तेषु आत्मत्वबुद्धिः तदेव कारणं तस्य तदेव निमित्तं निमित्तापाये तत्र नैमित्तिकस्याप्यपायः इति नियमः निमित्तापाये नैमित्तिकस्याप्यपायः इदानीम् अभिमानस्य निमित्तत्वम् अभिमान एव इदानीं नष्टः अतः तन्निमित्तपापादिकं न भवति इत्यर्थः तदेव हानम् उपपद्यते तदानीं त्यक्तुं शक्यते त्यज्यते च दृष्टान्तः उच्यते निमित्तापाये नैमित्तिकस्याप्यपायः इति नियमस्य दृष्टान्तः कः छत्रापाये इव छायापायः छत्रं यावत्पर्यन्तं धृतं भवति तावत्पर्यन्तं छाया भवति यदि छत्रमेव निवार्यते तदानीं छायापि निवारिता भवति छायानिवारणाय पुनः कार्यस्य निवारणाय पुनः यत्नः न कर्तव्यः कारणस्य निमित्तस्य नाशे अथवा निवृत्तौ सति नाम कारणे निवृत्ते सति कार्यस्यापि निवृत्तिः भवति यथा छत्रस्य निवृत्तौ छायायाः निवृत्तिः तद्वदत्र शरीरादि अभिमाननिमित्तपापादिकं शरीर अभिमाननाशादेव तत्र तेषामपि नाशः भवति तस्मात् अर्थात् अत्र शरीरादि अभिमानेन के दोषाः भवन्ति इति चेत् तत्र उच्यते अन्नमयादिशरीरे पुनः अहं मनुष्यः इति अभिमानः पुनः अहं ब्राह्मणः अहं क्षत्रियः इत्यादि पुनः वर्ण आश्रमादीनाम् अध्यासः क्रियते इत्येवं रूपेण मनुष्यत्व ब्राह्मणत्व गृहस्थत्वादि धर्मवति शरीरे मनुष्यः अहं ब्राह्मणोऽहं क्षत्रियोऽहम् इत्यादि रूपेण गृहस्थोऽहम् इत्यादि रूपेण वयोवस्था नाम वर्ण आश्रम वयोवस्थादि अध्यासाः अभिमानाः ये भवन्ति तान् निमित्तीकृत्य तत्र मनुष्यादिभिः तत्र प्रतिषिद्ध कर्म आचर्यते यदा तदानीं पापादिकं भवति इत्यर्थः तर्हि अत्र प्रसिद्धिरस्ति वा तथा इति तत्र उच्यते प्रसिद्धिस्तु लोके वर्तते एव इत्यर्थः अनन्तरं यथा तत्र उच्यते शरीराभिमाननिमित्ता हि सर्वे पाप्मानः हि शब्देन प्रसिद्धिः द्योत्यते अतः लोके इदं प्रसिद्धमस्ति इत्यर्थः अनन्तरं तस्मात् नाम इदानीं निगमनमुच्यते तस्मात् शरीराभिमाननिमित्तात् सर्वान् पाप्मनः शरीरप्रभवान् शरीरे एव हित्वा विज्ञानमय ब्रह्मस्वरूपापन्नः तत्स्थान् सर्वान् कामान् विज्ञानमयेनैव आत्मना समश्नुते सम्यक् भुङ्क्ते इत्यर्थः तस्मात् शरीराभिमाननिमित्तात् इदानीं शरीराभिमाननिमित्तान्येव सर्वाणि पापानि इत्युक्तं तर्हि शरीराभिमाननिमित्तात् निमित्तान् सर्वान् पाप्मनः शरीरप्रभवान्
शरीरे एव हित्वा शरीरेणैव जायते इदानीं शरीरे अभिमानः निमित्तभूतः आसीत् इदानीं शरीरे अभिमानः नष्टः अभिमान एव कारणमासीत् निमित्तमासीत् तस्य निमित्तस्य अभावे नैमित्तिकीभूत अथवा कार्यभूत पाप्मनः अपि नाशः भवति तत् त्यज्यते कुत्र त्यज्यते तादृश अभिमानस्य आश्रयः यः आसीत् तत्र त्यज्यते अभिमानस्य आश्रयः शरीरमासीत् तर्हि इदानीं शरीरे एव त्यजति शरीरे एव हित्वा अर्थात् जीवद्दशायामेव सः त्यजति इत्यर्थः यतः शरीरं तु जीवद्दशायामेव भवति स्थूलशरीरम् अतः सः जीवद्दशायामेव पाप्मादिकं त्यजति त्यक्त्वा विज्ञानमयब्रह्मस्वरूपापन्नः विज्ञानमयब्रह्मस्वरूपं प्राप्नोति प्राप्य तत्स्थान् सर्वान् कामान् विज्ञानमयेनैव आत्मना समश्नुते इदानीं शरीरे अभिमानं प्राप्य यद् पापादिकं भवति स्म तस्य त्यागः उक्तः ततः परं किं भवति इति चेत् विज्ञानमयस्वरूपेण तिष्ठति तदानीं तत्र विज्ञानमयब्रह्मस्वरूपापन्नः सः तत्स्थान् इत्युक्ते तत्र विद्यमानान् सर्वान् कामान् विज्ञानमयेनैव आत्मना भुङ्क्ते अनुभवति समश्नुते अश्नुते भुङ्क्ते समश्नुते सम्यगश्नुते सम्यक् भुङ्क्ते इत्यर्थः इति इदानीं विज्ञानमयकोशस्य तत्र विवरणं जातम् इदानीं सर्वान् कामान् समश्नुत इति इत्यस्ति इति शब्दः तत्र विज्ञानमयकोशस्य पर्यायस्य समाप्तिद्योतकः इति शब्दः इतः परं तस्यैष एव शारीर आत्मा यः पूर्वस्य तस्य पूर्वस्य मनोमयस्य आत्मा एषः एव शरीरे मनोमये भवः शारीरः एषः विज्ञानमयः पूर्वतनकोशे विद्यमानः सन् तस्य कोशस्य आत्मा वर्तते मनोमयस्य आत्मा वर्तते अयं विज्ञानमयः तस्यैष एव शारीर आत्मा यः पूर्वस्य मनोमयस्य एषः शारीरः शारीरो नाम शरीरे भवः शारीरः आत्मा च तथा च मनोमये भवः अयं मनोमये भवति इति मनोमये भवः शारीरः कः यः इत्युक्तं यः नाम य एष विज्ञानमयः प्रकृतः विज्ञानमयः यः वर्तते सः पूर्वतनस्य कोशस्य आत्मरूपः वर्तते इत्यर्थः तस्माद्वा एतस्माद् विज्ञानमयात् इत्युक्तार्थम् अग्रे ये मन्त्राः वर्तन्ते ते पूर्वमेव उक्ताः तेषाम् अर्थः पूर्वमेव उक्ताः यत् तस्माद्वा एतस्माद् विज्ञानमयात् अन्यो अन्तर आत्मा आनन्दमयः अर्थात् एतस्मात् तस्माद् एतस्मात् विज्ञानमयात् अन्यः कश्चन अन्तरः आत्मा वर्तते सः आनन्दमयः इत्यनेन इदानीं विज्ञानमय ध्यानं सुस्थं ततः परं विज्ञानमयस्यापि आत्मत्वं प्रतिषिध्य आनन्दमयस्य इदानीं पर्यायः आगतो वर्तते अतः आत्मा आनन्दमयः सः अन्यः अन्तरः आत्मा आनन्दमयः तेन एषः पूर्णो वर्तते स वा एष पुरुषविध एव तस्य पुरुषविधताम् अन्वयं पुरुषविधः इत्यादि अग्रे तस्य प्रियमेव शिरः मोदो दक्षिणः पक्षः प्रमोद उत्तरः पक्षः आनन्द आत्मा ब्रह्मपुच्छं प्रतिष्ठा तदप्येष श्लोको भवति इति तत्र अनुवाकः इदानीम् अवयवादिकं वक्तव्यं ततः प्राक् किञ्चिदुच्यते किमिति तस्माद्वा एतस्माद् इति उक्तार्थम् आनन्दमयः इति कार्यात्मप्रतीतिः अधिकारान् मयट् शब्दाच्च इदानीम् अन्योऽन्तरात्मा आनन्दमयः इति आरब्धम् अत्र कश्चन विचारो वर्तते अत्र अन्यः आत्मा आनन्दमयः इत्युक्तम् अधिकरणेषु तावत् ब्रह्मसूत्रे तत्र विचारः कृतः आनन्दमयादिकरणे एतेषु कोशेषु आत्मा कः इति
वस्तुतः आत्मा कः इति। कुतः? ब्रह्मविदाप्नोति परम् इति यः उपक्रमः शुद्धस्य ब्रह्मणः निर्देशनाय इदं प्रकरणम् आरब्धमस्ति। अतः ब्रह्मप्रकरणमिदम्। अनन्तरं तस्माद्वा एतस्माद् आत्मनः इत्यनेन आत्मत्वमपि तस्य प्रतिपादितं वर्तते। तथा च अभेदः जीवपरमात्मनोः अभेदः अत्र विवक्षितः इति ज्ञायते। तदर्थमेव पञ्चकोशानामपि निरूपणं क्रियते। तर्हि इदानीम् अन्तिमपर्याये तावत् ब्रह्मणः निर्देशः कर्तव्यो वर्तते। नो चेत् प्रकरणस्य यः आशयः सः न घटते। अतः यदर्थम् इदं प्रकरणम् आरब्धं, यच्च इदं प्रकरणं ब्रह्मप्रकरणं, तस्य अन्तिमपर्यायः अयमस्ति आनन्दमयः इति। अतः सर्वदापि केनचित् उपक्रम्य अन्ते उपसंहारः येन क्रियते तयोरुभयोरपि एकवाक्यत्वं सम्पाद्य तदेव तस्य प्रकरणस्य अर्थः इति निश्चीयते। तथा च अत्र ब्रह्मणः नाम ब्रह्मविदाप्नोति परमिति उपक्रमः, अनन्तरमत्र अन्योत्तर आत्मा आनन्दमयः इत्यादिना अन्तिमः पर्यायः उच्यते। अतः उपक्रमे यः अर्थः उक्तः उपसंहारेऽपि नाम तेनैव अर्थेन उपसंहारः कर्तव्यः इत्यतः आनन्दमयकोशस्य अन्तिमपर्यायः इत्यतः आनन्दमयस्यैव ब्रह्मत्वं स्वीकर्तव्यम् इति तत्र इतोपि नैके हेतवः प्रदर्श्यन्ते शङ्कराचार्याणाम् अपेक्षया पूर्वतनवृत्तिकारैः। तादृशवृत्तिकाराणां मतम् तत्र आलम्ब्य आचार्यैः आनन्दमय अधिकरणस्य विवरणं कृतम् आदौ। अनन्तरं स्वमतस्य नाम वस्तुतः तत्र विवक्षितं किं सूत्रैः विवक्षितं किम् इति वस्तुतः वृत्तिकारैः अपि सूत्रानुसारेण नाम सूत्रम् उपरितः अर्थात् आपाततः यदि पश्यामः वस्तुतः तत्र सूत्रकाराणामपि आनन्दमयकोशस्यैव ब्रह्मत्वप्रतिपादने तेषां तात्पर्यमस्ति इति भासते केवलसूत्राणां दर्शनेन। अनन्तरं भाष्यकारैः तत्र वस्तुतः विवक्षितः अर्थः कः इति स्वमतस्य उपस्थापनं कुर्वन्ति। अत्र इदानीं तावत् एषः यः आनन्दमयो वर्तते सः लोके ब्रह्मत्वेन प्रसिद्धः अथवा लोके वादिनः ब्रह्म इति वदन्ति, किन्तु तन्न इति साक्षादेव अत्र इदानीं प्रतिपाद्यते। अतः अन्योन्तरात्मा आनन्दमयः इति यदुक्तं प्रसङ्गात् आनन्दमयस्य वस्तुतः ब्रह्मत्वं नास्ति इति आदावेव तत्र भ्रमः निवार्यते। वाक्यमेवमस्ति आनन्दमय इति कार्यात्मप्रतीतिः अधिकारात् मयट् शब्दाच्च आदवेव स्पष्टीकुर्वन्ति। किमिति आनन्दमय इति यदत्र वर्तते आनन्दमयस्य वस्तुतः आत्मत्वं न चिन्तनीयं नास्ति इत्यर्थः। कुतः? कार्यात्मप्रतीतिः। अत्रापि आनन्दमय इत्यत्र कार्यात्मा एव उक्तः। कार्यात्मा नाम वस्तुतः आत्मा न, अपि तु विकारी एव सः, सोपाधिक एव सः। यथा इदानीम् अन्नमयादिषु आत्मत्वम् उक्तं तद्वदेव आनन्दमयपर्यायेऽपि एतादृशः सोपाधिकः एव आत्मा उक्तः, न तु शुद्धः आत्मा, कार्यात्मा एव सः। कुतः? अधिकारात्। अधिकारात् नाम अन्नमयादिप्रवाहं यदि पश्यामः अनात्मप्रवाहः अयमस्ति। अन्तिमपर्याय इत्येतावता तत्प्रवाहपतितस्य मध्ये अकस्मात् अन्य अर्थपरिकल्पनं नाम तस्यैव स्वरूपत्वपरिकल्पनम् अन्याय्यम्। अतः यथा अन्नमय इत्यत्र मयडादयः श्रूयन्ते विकारार्थे मयट्, तादृशमयट् प्रत्ययः श्रूयते, तद्वदेव आनन्दमय इत्यत्रापि मयट् प्रत्ययः श्रूयते। अतः अपि च प्रियशिरस्त्वादिकल्पना यथा अन्नमयादिषु श्रूयते तद्वत् अङ्गकल्पना आनन्दमयपर्यायेऽपि श्रूयते। अतः तस्य विकारः नाम विकारत्वमेव वक्तव्यं। यदि विकारः तर्हि तस्य आत्मरूपत्वं न सम्भवति, शुद्धात्मरूपत्वं न सम्भवति। कुतः? विकारस्य कस्यचन आत्मत्वम् यदि उच्यते अनित्यत्वप्रसङ्गः स्यात्। आत्मा तु न अनित्यः, सत्यं ज्ञानमनन्तं ब्रह्म इत्यत्र आत्मनः नित्यत्वं प्रतिपाद्यते इत्यतः तादृश आत्मस्वरूपं वक्तव्यं यच्च नित्यं वर्तते।
आनन्दमयस्य यदि आत्मत्वम् इति निर्णीयते तदानीम् अस्यापि अनित्यत्वापत्तिः नाम अस्य अनित्यत्वात् आत्मनः अपि अनित्यत्वापत्तिः अतः आनन्दमयः कार्यात्मा एव न तु शुद्धात्मा इति आदावेव स्पष्टीकुर्वन्ति आनन्दमयः इति कार्यात्मप्रतीतिः अधिकारात् मयट् शब्दाच्च इत्युच्यते मयट् शब्दोऽपि अत्र श्रूयते अतः कार्यात्मनः एव अत्र प्रतीतिः भवति न तु कारणात्मनः कार्यात्मा कारणात्मा इति तत्र आत्मा द्विविधः नाम वस्तुतः द्विविधः न किन्तु जीवः कार्यात्मा इत्युच्यते यतः अन्तःकरणादिषु प्रतिबिम्बितं सत् चैतन्यं जीवत्वं प्राप्नोति अथवा अवच्छिन्नं वा तथा च तत् कार्यात्मा अनन्तरं परमात्मा शुद्धः अतः कार्यात्मा कारणात्मा न कारणात्मा अत्र उच्यते मयट् शब्दाच्च इति हेत्वन्तरम् उच्यते अविद्योपादिकस्य जीवस्य अत्र आनन्दमयत्वं प्रतिपादितमस्ति अर्थात् जीवस्य त्रीणि शरीराणि सन्ति स्थूलशरीरं सूक्ष्मशरीरं कारणशरीरं तत्र स्थूलशरीरम् एव अन्नमयः इत्युच्यते सूक्ष्मशरीरे कोशत्रयं वर्तते प्राणमयकोशः मनोमयकोशः विज्ञानमयकोशः इति अन्तिमं शरीरम् इदं भवति कारणशरीरं तस्मिन् कारणशरीरे अन्तर्भवति आनन्दमयः कारणशरीरं नाम अविद्या तथा च कारणशरीर उपहितः भवति जीवः अथवा अवच्छिन्नः भवति जीवः तादृशस्य जीवस्य अविद्या एव उपाधिः अतः आनन्दमयः इत्युक्ते अविद्योपादिकः सः भवति अतः आनन्दमयत्व तत्र यद्यपि कार्यात्मा इत्यनेन जायते इति न अर्थः स्वीकर्तव्यः अत्र कार्यात्मा इत्युक्ते सोपादिकः इति स्वीकर्तव्यं यतः जीवस्यापि तत्र सृष्टिः नास्ति अविद्यायाः सृष्टिः नास्ति अविद्या न जायते एवमेव ईश्वरोऽपि न जायते जीवः न जायते जीवेश्वरयोर्भेदः न जायते इति अनादिषट् पदार्थाः वेदान्तिभिः स्वीक्रियन्ते यथा जीव ईशो विशुद्धाचित् तथा जीवेशयोर्भिदा अविद्यातच्चितोर्योगः षडस्माकमनादयः तत्र जीवः ईश्वरः शुद्धं चैतन्यम् अनन्तरं अविद्या तच्चितोर्योगः जीवेश्वरयोर्भेदः इत्येवं षट् पदार्थाः अनादिपदार्थाः न जायन्ते अतः वस्तुतः अत्र जनितत्वं स्वीकृत्य तस्य कार्यत्वम् उक्तमिति नार्थः यदि अनादिः अस्ति अविद्या तर्हि अनादिकालादेव अविद्या रूप उपाधिवशात् जायमान जीवत्वमपि वर्तते इत्यर्थः अतः जीवत्वं जायते इति वक्तुं न शक्यते तर्हि तस्य कार्यत्वं जन्यत्वं वक्तुं न शक्यते तथा च अत्र कार्यत्वं नाम कार्यात्मा इत्यस्य कः आशयः सोपाधिकः इत्यर्थः यतः सः नाम तादृश उपाधेः नाशः वर्तते अनादिश्चेदपि अविद्यादयः नश्यन्ति अतः यः अनादिः सः अनन्तः इति तु व्याप्तिर्नास्ति अनादित्वेपि माया नश्यति जीवः नश्यति नाम जीवत्वं नश्यति ईश्वरत्वं नश्यति एवं रूपेण जीवेश्वरयोर्भेदो नश्यति मोक्षे सति तर्हि कार्यत्वम् इत्युक्ते अत्र सोपाधिकत्वम् अतः सोपाधिकत्वं तु न स्वरूपभूतं तन्नश्यति निरुपाधिकत्वमेव स्वरूपभूतं वर्तते इति तत्र किमुक्तम् आनन्दमय इत्युक्ते तत्र विकारात्मा इति न स्वीकर्तव्यं कार्यात्मा इत्युक्ते अत्र सोपाधिकः जीवः इत्यर्थः तदधिकारपतितश्च अयम् आनन्दमयः ततः प्राक् अन्नादिमया हि कार्यात्मानः भौतिकाः इह अधिकृताः अधिकारो नाम कोऽर्थः अत्र हेतुद्वयम् उक्तम् अधिकारात् मयट् शब्दाच्च आनन्दमयः इति कार्यात्मप्रतीतिः अधिकारात् मयट् शब्दाच्च इति वाक्यमस्ति तत्र हेतुद्वयं प्रतिपादितं किमिति अधिकारात् तस्य विवरणं कुर्वन्ति अन्नादिमयाः हि कार्यात्मानः भौतिकाः इह अधिकृताः अधिकारो नाम अन्नादिमयाः कार्यात्मानः ते अन्नमयरूपविकारेण तत्र अवच्छिन्नः यः वर्तते तादृशाः अत्र गृहीताः सन्ति अतः अन्नादिमयाः हि कार्यात्मानः भौतिकाः भूतात् जायमानाः अत्र अधिकृताः सन्ति तादृश अधिकारे एव आनन्दमयोऽपि पतितो वर्तते इति एकः हेतुः
तदधिकारपतितश्च अयम् आनन्दमयः। तादृश विकार पतितत्वादि विकारप्रवाह पतितत्वम् आनन्दमये वर्तते। अतः तदधिकारपतितश्च अयम् आनन्दमयः। अनन्तरं मयच्च अत्र विकारार्थे दृष्टा। द्वितीयः हेतुः उच्यते मयट् प्रत्ययोऽपि श्रूयते। प्रथमः हेतुः अधिकारः इति, नाम भौतिकानाम् अधिकारः अत्र वर्तते। अतः तदधिकारपतितत्वात् आनन्दमयस्यापि भौतिकत्वम्, अत एव तस्य अनित्यत्वम्, अत एव तस्य अनात्मत्वम्। द्वितीयं तावत् मयट् शब्दः श्रूयते, मयट् प्रत्ययः श्रूयते अत्र। यथा अन्नमयः इत्यत्र मयट् प्रत्ययः विकारार्थकः इति स्वीकृतम्, अन्नविकारः इति। तद्वदत्रापि आनन्दमयः इत्यत्र मयट् प्रत्ययस्य कोऽर्थः इति विचारिते सति वृत्तिकारेरुच्यते मयट् प्रत्ययस्य यथा विकारे प्रयोगः तद्वत् प्राचुर्ये अपि प्रयोगो वर्तते। अतः प्राचुर्यार्थः स्वीकर्तव्यः आनन्दप्रचुरः इति वृत्तिकारैः सिद्धान्तीकृतम्। किन्तु तन्निराक्रियते। इदानीं किमिति, अत्र मयट् प्रत्ययः यः वर्तते सः विकारार्थक एव इति निश्चीयते। कुतः? तदधिकारपतितत्वादेव। विकारस्य केवलस्य विकारार्थकत्वं विहाय प्राचुर्यार्थस्वीकारे तत्र कोऽपि न्यायः नास्ति, कोऽपि तर्कः नास्ति, हेतुः नास्ति। अतः अत्रापि श्रूयमाण अन्तिमपर्याये आनन्दमयपर्याये श्रूयमाणस्यापि मयट् प्रत्ययस्य विकारार्थकत्वमेव स्वीकर्तव्यम् इत्यर्थः। इति एकम्। यदि प्राचुर्यः इति अर्थः स्वीक्रियते तदानीं को दोषः इति अग्रे विचार्यते। तथा च अत्र किं जातं, मयट् च अत्र विकारार्थे दृष्टः इति निर्णयः प्रथमम् उच्यते। विकारः एव अत्र अस्य अर्थः इति। कुतः? यथा अन्नमय इत्यत्र दृष्टान्तः उच्यते, अन्नमयः इत्यत्र यथा विकार, तत्र वस्तुतः उभयमपि स्वीकर्तुं शक्यते। अन्नप्राचुर्यम् इति स्वीकर्तुं शक्यते स्म, किन्तु अन्नप्राचुर्यम् इति प्राचुर्यार्थे मयट् न स्वीकृतः, अपि तु विकारार्थे मयट् स्वीकृतः। तद्वदेव अत्रापि मयट् श्रूयते। तस्य श्रूयमाणस्य पूर्वतनकोशेषु श्रूयमाणः यः मयट् प्रत्ययः विकारार्थकः इति स एव अत्र तस्मिन्नेव अर्थे अस्य मयट् प्रत्ययस्य स्वीकारः कर्तव्यः। यदि प्राचुर्यार्थ नाम यदि प्राचुर्यम् इति यथा वृत्तिकाराणां पक्षः वर्तते, तस्मिन् पक्षे तावत् प्राचुर्यम् इति स्वीक्रियते चेत् को अर्थः भवति? आनन्दप्रचुरः इति अर्थः भवति। समीचीनम्। आनन्दप्रचुरः इति अर्थः भवति। सुषुप्त्यवस्था उच्यते कारणशरीरं, केवलकारणशरीरं नाम अविद्योपाधिकशरीरं यत्र भवति तत् अविद्यारूपं शरीरं, तत्तु सुषुप्तम् अनुभूयते, सुषुप्तम् आनन्दप्राचुर्यम् अनुभूयते इति यदि उच्यते, तत्कारणात् अत्र प्राचुर्यार्थकमयट् इति यदि उच्यते, तदानीं को दोषः इति चेत् अपरोऽपि दोषः अस्ति। यदा तत्र सुखप्रचुरः आनन्दप्रचुरः अयमात्मा, नाम इदानीं वृत्तिकाराणां मतं नाम पूर्वपक्षिणां मतं किमिति, आनन्दमयः इत्युक्ते आत्मैव, तथा च अत्र श्रूयमाणमयट् प्रत्ययस्य प्राचुर्यमर्थः, तथा च आनन्दप्रचुरः इति अर्थः सिद्ध्यति। सुषुप्त्यवस्थायाम् आनन्दप्राचुर्यम् अस्माभिः अनुभूतं, सा सुषुप्त्यवस्था एव अविद्यारूपशरीरमस्ति, कारणशरीरम्। अतः अस्य आनन्दमयस्य आनन्दप्राचुर्यम् इति अर्थः प्राचुर्यार्थे मयट् प्रत्ययः स्वीकर्तव्यः इति इदानीं सः पक्षः। सः पक्षः विचारणीयः। यदि सः पक्षः स्वीक्रियते तदानीं को दोषः इति चेत्, आनन्दप्रचुरः इत्यस्य प्रयोगः कदा स्वीक्रियते अस्माभिः? प्रायः आनन्दो वर्तते, किञ्चित् दुःखमपि वर्तते, तथा च दुःखस्य अल्पत्वम्, आनन्दस्य अतिशयितत्वं नाम प्राचुर्यं वक्तव्यम्। एवं खलु, आधिक्येन आनन्दः वर्तते, किञ्चित् दुःखमपि अस्ति इति अर्थः प्रतीयते। किन्तु सत्यं ज्ञानमनन्तं ब्रह्म आनन्दो ब्रह्मेति व्यजानात् इत्यादिषु सर्वेष्वपि निरतिशय आनन्दस्वरूपत्वं ब्रह्मणः प्रतिपादितम्। तत्रैव उपनिषदः तात्पर्यं वर्तते। अन्यत्रापि अत्रापि भवति, रसो वै सः रसगुह्येवायं लब्ध्वा आनन्दी भवति। बहुत्र उच्यते आनन्दरूपत्वं ब्रह्मणः। तर्हि इदानीम् आनन्दस्वरूपत्वं तदपि सङ्कोचकाभावात् निरतिशयत्वं स्वीकर्तव्यं तस्य।
तादृश निरतिशय स्वरूपः आत्मा इति अर्थः इदानीं नायाति। कुतः? आनन्दप्रचुरः, आनन्दस्य आधिक्यम्, नाम आधिक्यं नाम कोऽर्थः? तत् प्रतियोगिनः अपि अल्पत्वं सूचितं भवति। तत् प्रतियोगिनः अल्पत्वं यद्यपि सूच्यते तथापि तस्य अभावस्तु न सूच्यते। इदानीं कीदृशार्थः अस्माभिः विवक्षितः? वस्तुतः दुःखाभाव विशिष्ट आनन्दरूपः इति वक्तव्यम्। नाम केवलम् आनन्दरूपत्वं खलु वक्तव्यं, दुःखं नास्त्येव। किञ्चित् दुःखमस्ति, आधिक्येन आनन्दः वर्तते इति अर्थस्तु उपनिषदा न प्रतिपाद्यते। तथा प्रतिपादने तस्य तात्पर्यं नास्ति। अतः प्राचुर्यम् इति अर्थः स्वीक्रियते। तस्य प्रतियोगिनः अल्पत्वम्, अल्पत्वं नाम कोऽर्थः? तादृश अल्पपरिमाणेन वर्तमानत्वम् उच्यते इत्यर्थः। अतः तत् स्वीकर्तुं न शक्यते। अतः आनन्दप्राचुर्यम् इति प्राचुर्यार्थकमय तत्र स्वीकर्तुं न शक्यः। अतः यथा अन्नमयः इत्यत्र अस्माभिः विकारः इत्येव समग्रतया अर्थः स्वीकृतः, तद्वदेव अत्रापि स्वीकर्तव्यम्। तस्मात् कार्यात्मा आनन्दमयः प्रत्येतव्यः। तस्मात् कार्यात्मा एव आनन्दमयो वर्तते। इतोपि हेतुः उच्यते। इदानीं के हेतवः उक्ताः? अधिकारात्, अनन्तरं मयत् शब्दाच्च हेतुद्वयम् उक्तम्। इतोपि प्रयोजकमुच्यते सङ्क्रमणाच्च। तत्र अग्रे उपसङ्क्रमणं श्रूयते। तत्र अन्नमयादिभ्यः प्राणमयम् उपसङ्क्रामति, अनन्तरं प्राणमयात् मनोमयम् उपसङ्क्रामति इत्यादि उपसङ्क्रमणश्रुतिः अग्रे श्रुता वर्तते। उपसङ्क्रमणं नाम कोऽर्थः इति अग्रे पुनः तदर्थमेव कश्चन भागो वर्तते। वस्तुतः उपसङ्क्रमणं किं रूपम् इति तत्तु तत्र निर्णीयते। इदानीं वयं सामान्यतया स्वीकृत्य विचारयामः। उपसङ्क्रमणं नाम प्राप्तिः अथवा बाधः इति अर्थद्वयं भवति। उपसङ्क्रमणं नाम प्राप्तिः अथवा बाधः। तर्हि इदानीम् अस्याम् अवस्थायाम् इदं चिन्त्यते, उपसङ्क्रमणं यदि प्राप्तिः अथवा उपसङ्क्रमणं यदि बाधः, अयं नाम अत्र पक्षद्वयेपि आनन्दमयस्य आत्मत्वं न सम्भवति। कुतः? उपसङ्क्रामति इति श्रूयते। सङ्क्रमणश्रुतेः तत्र किं भवति? एवम् अर्थस्वीकारे वस्तुतः आनन्दरूपस्य ब्रह्मणः उपसङ्क्रमणं न सम्भवति। प्राप्तिर्वा बाधो वा शुद्धरूपस्य आत्मनः न सम्भवति। अतः सङ्क्रमणाच्च इत्यपि एकः हेतुः भवति। सङ्क्रमणं श्रूयते, एतादृशसङ्क्रमणं प्राप्त्यर्थे वा बाधार्थे वा शुद्धे आत्मनि न सङ्गच्छते। अतः किं न स्वीकर्तव्यम्? उपसङ्क्रमणश्रुत्या विरोधः भवति इत्यतः आनन्दमयः, नाम आनन्दमयपर्यायेपि सङ्क्रमणं श्रूयते, उपसङ्क्रमणं श्रूयते। अतः अस्यापि उपसङ्क्रमणमस्ति चेत् आनन्दमयस्यैव ब्रह्मत्वं स्वीक्रियते चेत् ब्रह्मणः बाधो वा ब्रह्मणः प्राप्तिर्वा इति वक्तव्यम्। तन्न सम्भवति इति इदानीं प्रतिपाद्यते। सङ्क्रमणाच्च आनन्दमयम् आत्मानम् उपसङ्क्रामति इति वक्ष्यति। अग्रे आनन्दमयमात्मानमुपसङ्क्रामति इत्यादि अग्रे आयाति। तथा च अत्र आनन्दमयस्यापि उपसङ्क्रमणं श्रूयते। इदं तु शुद्धात्मस्वीकारे एतादृश उपसङ्क्रमणं न सम्भवति। कार्यात्मनां च सङ्क्रमणम् अनात्मनां दृष्टम्। तर्हि उपसङ्क्रमणं नाम सङ्क्रमणम् इति एकदेशादपरदेशसङ्क्रमणम् इत्यपि लोके वर्तते। एतादृशसङ्क्रमणं प्राप्तिर्वा अथवा सङ्क्रमणं नाम पूर्वतनस्य त्यागः इत्यादि रूपेण यदि स्वीक्रियते तदानीमपि तत्र कार्यात्मनामेव दृष्टं नाम एतादृशक्रिया सङ्क्रमणरूपक्रिया कुत्र सम्भवति इति चेत् कार्यात्मन्येव सम्भवति। यतः अविकार्योऽयमुच्यते इत्यादि श्रुत्या आत्मनः क्रियारहितस्वरूपमुच्यते इत्यतः तादृशक्रियारहिते आत्मनि तस्य एतन्न सम्भवति, सङ्क्रमणं न सम्भवति। अतः
संक्रमणकर्मत्वेन च आनन्दमयः आत्मा श्रूयते। अत्र कथं आत्मा श्रुतः? संक्रमणकर्मत्वेन। उपसंक्रामति इत्यनेन संक्रमणकर्मत्वम् उक्तम्, अतः संक्रमणकर्मत्वेन च आनन्दमयः आत्मा श्रूयते। आत्मानम् आनन्दमयम् आत्मानम् उपसंक्रामति इत्यस्ति, यथा अन्नमयमात्मानम् उपसंक्रामति इत्यत्र, यथा तथा। न च आत्मनः एव उपसंक्रमणम्, तर्हि आत्मा एव आत्मानं प्राप्नोति इति भवति इदानीम्। अतः आत्मनः उपसंक्रमणं वस्तुतः नास्ति। आत्मनः न च आत्मनः एव उपसंक्रमणं नाम इदानीं यः संक्रमिता वर्तते तस्य संक्रमितुः एवं विधः परब्रह्मस्वरूपत्वात् आनन्दमयस्यापि ब्रह्मत्वे स्वस्यैव स्वेन उपसंक्रमणम् इति प्रसज्येत। आनन्दमयः परं ब्रह्म, सः इदानीम् आनन्दमयं प्राप्नोति इत्युक्ते स्वयं स्वं प्राप्नोति इत्यर्थः भवति। अतः न च आत्मनः एव उपसंक्रमणम् अधिकारविरोधात् असम्भवाच्च। अधिकारविरोधात् नाम सर्वत्रापि अन्यः अन्यत् प्राप्नोति इत्यस्ति। अस्मिन् पर्याये यदि आनन्दमयस्य ब्रह्मत्वं स्वीक्रियते चेत् स्वं स्वयं प्राप्नोति इति अर्थः आयाति। तथा च कर्मकर्तृविरोधः भवति। कर्मकर्तृविरोधः नाम स्वयमेव कर्ता, नाम उपसंक्रमिता स्वयमेव, अनन्तरम् उपसंक्रमणकर्मापि स्वमेव। तर्हि कर्मकर्तृविरोधः इति सर्वत्र नाम तत्र विरोधाय इदं तु न सङ्गच्छते। असम्भवाच्च इति अत एव उच्यते। असम्भवः। रामः ग्रामं गच्छति इति भवति, किन्तु रामः रामं गच्छति इति तु न भवति। स्वस्मिन् क्रियायाः अभावः नाम अर्थात् संक्रमणकर्तुः एवं विधः प्रकाशात् अन्यस्यैव अन्नमयादेः संक्रमणकर्मत्वं प्रकृतम्। अन्यत्र सर्वत्रापि यः एवम् इत्यस्मिन् अर्थे श्रुतमस्ति। तर्हि अत्र एवं विद्यः वर्तते, नाम विज्ञानमयः आत्मा इति यः चिन्तयति सः इदानीम् आनन्दमयमात्मानोपसंक्रामति इत्युक्ते अर्थः भवति स्वमेव प्राप्नोति इति भवति। यतः आनन्दमयोऽपि ब्रह्मैव, स्वयम् इदानीं ब्रह्म प्राप्नोति इति भवति। तत्तु न सम्भवति। न हि आत्मना एव आत्मनः उपसंक्रमणं सम्भवति। तदेव स्वेनैव स्वस्यैव प्राप्तिः तन्न भवति। कुतः? प्राप्तिः उच्यते चेत् प्राप्तिरूपक्रियायाः कर्मापि स्वमेव। किं प्राप्नोति? स्वं प्राप्नोति। केन प्राप्यते? स्वेन प्राप्यते। स्वेन इत्युक्ते अर्थः स्वप्राप्तिरूपक्रियायां कर्ता स्वमेव इति जातम्। तथा च स्वस्यैव कर्तृत्वं स्वस्यैव कर्मत्वम् एतत् विरुद्धम्। न हि आत्मना एव आत्मनः उपसंक्रमणं सम्भवति स्वात्मनि भेदाभावात्। यदि प्राप्तिः तदानीम् अवश्यमेव भेदः वक्तव्यः। किमिति? रामः ग्रामं गच्छति इत्युक्ते ग्रामगमनरूपक्रियया यत् प्राप्यते तस्य कर्मत्वं। किं प्राप्यते? ग्रामः प्राप्यते। प्राप्यते कुतः? यतः ग्रामः न रामः, रामात् भिन्नः अस्ति ग्रामः। प्राप्तिर्नाम कुत्र उच्यते? अप्राप्तस्य खलु प्राप्तिः। अप्राप्तं किञ्चित् स्वरूपं न प्राप्तमिति नास्ति, स्वरूपं सर्वदा प्राप्तमेव। तर्हि स्वस्मात् भिन्नस्यैव प्राप्तिः सर्वदा वक्तव्या। तर्हि इदानीम् उपसंक्रामते इत्युक्ते स्वभिन्नं किञ्चित् उपसंक्रामति इति वक्तव्यम्। आनन्दमयस्य ब्रह्मत्वे स्वमेव स्वयं प्राप्नोति इति भवति। तदानीं स्वस्मिन् कर्तृकर्म विरोधः भवति। आत्मभूतं च ब्रह्म। अत्र प्राप्नोति इत्यस्य अर्थः यदा पूर्वतनकक्ष्यायां कदाचित् उक्तं खलु ब्रह्मविदाप्नोति परं, तत्रापि अयं दोषः भवितुम् अर्हति। तत्र तु नास्ति प्राप्नोति इत्यस्य अन्यः अर्थः इति उक्तं खलु। तत्र तु श्रुतिरेव वर्तते इति एकं प्रमाणमस्ति। अतः अस्माभिः तथा व्याख्यानं कर्तव्यं भवति। नाम प्राप्यते इत्युक्ते सा प्राप्तिः, प्राप्तस्यैव प्राप्तिः गौणी प्राप्तिः इति। तत्र तु प्रयोजनमस्ति। यतः श्रुतेः अर्थः निरुक्तः भवति, तदेव अत्र विवक्षितञ्च। यतः तत्र केवलम् अज्ञानरूपप्रतिबन्धकस्य निवारणमात्रेण विद्यमानस्वरूपमेव पुनः प्राप्तमिव भवति इति तत्र व्याख्यानं भवति। अत्र तावत् कः अधिकारः कः? सर्वत्रापि अन्नमयः, प्राणमयः, मनोमयः, विज्ञानमयः इत्यत्रापि प्राप्तिरुच्यते खलु।
उपसङ्क्रमणमुच्यते। यदि अत्र केवलं तादृश अर्थं परित्यज्य, नाम अन्यप्राप्तिः इति मुख्यार्थं परित्यज्य केवलम् अस्मिन्नेव पर्याये गौणार्थकत्वस्वीकारे कः न्यायः इति वक्तव्यं भवति। एवं खलु? इदानीं चतुर्ष्वपि पर्यायेषु कः अर्थः स्वीकृतः? प्राप्तिरित्युक्ते मुख्यप्राप्तिरेव स्वीकृता, स्वस्य भिन्नस्य प्राप्तिः स्वीकृता। इदानीं तावत् स्वस्यैव प्राप्तिः इति कथम्? यदि स्वीक्रियते तदानीं न्यायविरोधोऽपि भवति, अधिकारविरोधोऽपि भवति। मयट् प्रत्ययः श्रूयते, तस्य विकारः विकारार्थकत्वं श्रूयते, तत् अधिकारपतितत्वात् अनात्मप्रवाहपतितत्वाच्च इति एवं रूपेण नैके विरोधाः भवन्ति। तत्र तु तथा विरोधः न भवति। तत्र षड्विधतात्पर्यलिङ्गैः सः अर्थः अवधृतो वर्तते। अत्र तु तथा अर्थः निर्णीतुं न शक्यः विरोधात्। अधिकारात् मयट् शब्दात् च इति तु सम्यक् अवगतम् आचार्य। सङ्क्रमणात् इत्यत्र किञ्चित् कन्फ्यूजन् अस्ति। सङ्क्रमणम् इत्युक्ते विकारम् इति निर्णीतुं शक्यते वा? तर्हि तु ब्रह्मणः विकारः अन्य अपरब्रह्मणः जगत् सर्वं ब्रह्मणः विकारमेव इति कथितुं शक्यते। तर्हि तत् सङ्क्रमणम् इति कथितुं न शक्यते वा? अत्र का स्थितिः? इदानीं ब्रह्मवित् इति, नाम इदानीम् एवं वित् इति उच्यते खलु, तस्य सङ्क्रमणम् उच्यते। तत्र अग्रे अस्ति तद् वस्तुतः, सः विचारः पुनरायाति। इदानीं केवलं तैः इदानीम् आनन्दमयस्य ब्रह्मत्वनिराकरणम् आरब्धमिति कृत्वा तैः किञ्चित् अत्र उच्यते। अग्रे पुनः सः विचारः अस्ति उपसङ्क्रमणशब्दस्य कोऽर्थः इति वस्तुतः चिन्तनं तत्र वर्तते। इदानीं तावत् प्राप्तिः इति अर्थस्वीकारे प्रसिद्धः अर्थः इति कृत्वा प्राप्तिरिति चेत् मुख्यप्राप्तिः अत्र न सम्भवति। तर्हि गौणप्राप्तिः इति स्वीकारे अपि तस्य किञ्चित् प्रयोजनं स्यात्, विशेषप्रयोजनं स्यात्, न्यायोऽपि स्यात्। तदुभयोऽपि विरुध्यते अत्र। यथा मुख्यप्राप्तिः इति स्वीकारः, गुणप्राप्तिः इति स्वीकृते सत्यपि अन्ये विरोधाः न परिह्रियन्ते खलु। अस्तु अस्तु, अवगतम्। अन्ये न्याय, इदानीम् उदाहरणार्थं मयट् प्रत्ययस्य वा अन्ये तु विरोधाः भवन्त्येव, किञ्च अधिकारः साक्षात् अत्र दृश्यते। अन्यत् अन्यत् प्राप्नोति इति मुख्यप्राप्तिरेव चतुर्ष्वपि पर्यायेषु श्रुतं वर्तते, प्राप्तिः श्रुता अस्ति। किमर्थम् अत्र केवलम् अस्मिन् पर्याये त्यज्यते? त्यागे किं प्रमाणम्? मुख्यप्रमाणस्य वर्तमानत्वे एव त्यागः कर्तुं शक्यः, प्रशस्तः। अत्र प्रमाणमेव नास्ति तथा त्यागे। अतः तत्प्रवाहपतितत्वात् तस्यापि तद्रूपत्वम् इत्येव चिन्त्यते सर्वदा। नो चेत् प्रबलप्रमाणं स्यात्, तद्बाधकप्रबलप्रमाणमस्ति चेदेव सः अर्थः त्यक्तुं शक्यः। इदानीं प्रबलप्रमाणाभावात् तदधिकारपतितत्वाच्च अन्येषामपि यदि इदानीम् एवं स्वीक्रियते चेत् अन्येषामपि विरोधः भवति इति कृत्वा एतादृश सन्दर्भे तस्यापि वस्तुतः मुख्यप्राप्तिर्न सम्भवति इत्येव अर्थः। गौणप्राप्तिस्तु स्वीकर्तुं न शक्यते इति। अतः आनन्दमयः तत् पुनः सः विचारः अस्ति, इदानीं केवलं सूत्ररूपेण तैः अत्र प्रतिपादितम्। अतः अधिकारविरोधात् असम्भवाच्च मुख्यप्राप्तिस्तु न सम्भवति। तर्हि गौणप्राप्तिः भवति वा, तस्य प्रयोजनमस्ति वा इति तु यदा संक्रमणश्रुतेः विचारः क्रियते तदानीं स्पष्टीक्रियते। न हि आत्मना एव आत्मनः उपसङ्क्रमणं सम्भवति। ब्रह्मविदः अत्र उच्यते, ब्रह्मवित् उपसङ्क्रामति इति। तर्हि ब्रह्मविदः ब्रह्मप्राप्तिः इत्युक्ते स्वस्य नाम स्वयं ब्रह्म भूत्वा सः मुख्यप्राप्तिः तस्य न सम्भवति। स्वात्मनि भेदाभावात् आत्मभूतञ्च ब्रह्म संक्रमितुः। यः अत्र संक्रामति तस्य आत्मभूतं स्वरूपमेव वर्तते ब्रह्म इति एकम्। एतत् कथं वस्तुतः अयं निर्णयः, एतादृश निर्णयः कथं प्राप्तः इति चेत् अधिकारविरोधात् मयच्च अत्र विकारार्थे श्रूयते इति द्वयं, तृतीयमपि किञ्चिदुच्यते शिर आदिकल्पना अनुपपत्ते। तर्हि अनुपपत्तयः बह्व्यः सन्ति अत्र। अतः कथञ्चिदपि तत्र उपसङ्क्रमणं तत्रापि विरोधः प्रदर्शित एव, किन्तु उक्तविधया तस्य गौणत्वमपि वक्तुं न शक्यते इत्यर्थः। कुतः शिर आदिकल्पना अनुपपत्तेश्च। पुनः तत् कथञ्चित् गौणत्वं स्वीक्रियते, प्रमोद उत्तरः पक्षः। तर्हि अङ्गत्वं कस्य सम्भवति? एतादृश अवयवत्वं सावयवत्वं कस्य? शुद्धस्य तु न सम्भवति इति विरोधः इत्यर्थः।
अग्रिमभागं वयं श्वः पश्यामः। तथा च अत्र अस्माभिः आत्मभूतं च ब्रह्म संक्रमितुः शिरादिकल्पनानुपपत्तेश्च इति तत्र स्थग्यते। श्वः इतः आरभ्यते। संशयाः सन्ति वा, विचाराः सन्ति वा? नमो नमः महोदय। यः भवद्भिः उक्तम् आसीत् हा, यथा घटस्य आधारम् अधिकरणं मृत्तिका अस्ति न तु उत्पीठिका इति, तथा जीवस्य आधारं शरीरं न भवति। जीवस्य आधारः कः भवति, किं भवति? जीवः शरीरे वर्तते, शरीरेव वर्तते सः। उपाधयः ये सन्ति इत्युक्ते तत्र आधारः इत्युक्ते स्थितिकारणम् इति केवलं स्वीक्रियते चेत् उत्पीठिका भवति घटस्य। किन्तु तत्र तथा स्थितिकारणत्वं नोक्तं, केवलस्थितिकारणत्वं नोक्तम्, अपि च वर्तमानकाले स्थितिकारणत्वमपि नोक्तम्। त्रिषु कालेषु स्थितिः कुत्र भवति इति यदा चिन्त्यते तदानीम् उत्पीठिकादयः न भवन्ति इति निषेधः कृतः। मृत्तिका एव तस्य स्थितिकारणं भवति। मृत्तिका अवयवेषु मृत्तिकारूप नाम उपादानकारणे एव कार्यं तिष्ठति, त्रिष्वपि कालेषु तिष्ठति इति आशयः। जीवस्य तु इदानीं स्थितिकाले आश्रयः शरीरमेव। आत्मनस्तु एवं रूपेण स्थितिः न भवति, नाम स्वयमेव तिष्ठति आत्मा। सर्वेषाम् अन्येषां स्थितिकारणं भवति, न तु स्वस्य, नाम किञ्चित् स्वस्य अन्यत् कारणमस्ति इति तु नास्ति। नाम यदि शरीरं न भवति जीवोऽपि न भवति। हा, शरीरसहिततया एव तस्य जीवत्वं। जीवो नाम जीव प्राणधारणे इति धातुः। तर्हि प्राणान् धरति सः। प्राणधारणार्थं शरीरम् अपेक्षते एव। वस्तुतः प्राणाः एव एकं शरीरमस्ति खलु। प्राणः अपि शरीरं, मनः अपि शरीरं, बुद्धिरपि शरीरं, तथा च शरीरत्रयं वर्तते, कोशपञ्चकं वर्तते। एतत् मिलित्वा तस्य जीवत्वम् उच्यते इत्यर्थः। आत्मनः तु एवं नास्ति, शुद्धात्मनः एवं रीत्या आश्रयः नास्ति। स एव सर्वस्य आश्रयः। अद्वैते जीव तथा आत्मभेदः अस्ति वा अद्वैत सिद्धान्ते? हा, आत्मभेदो नाम व्यावहारिकभेदः वर्तते, पारमार्थिकभेदो नास्ति। सर्वत्रापि एवमेव। यत्र क्वचित् भेदः दृश्यते स सर्वोऽपि भेदः व्यावहारिकः। तथा च व्यावहारिकभेदं स्वीकृत्यैव पारमार्थिकभेदं निषेधामः। यथा घटः मृत्तिका अनयोर्भेदो अस्ति न वा इति पृष्टे सति यदि नास्ति इति उच्यते तदानीं कस्याम् अवस्थायाम् उच्यते? बाधानन्तरम् उच्यते। अर्थात् यदि घटः मृत्तिका एव स्यात् तर्हि घटे यथा मृत्तिकायां जलं नानेतुं शक्यते तद्वत् घटेऽपि जलं नानेतुं शक्येत। तर्हि कश्चन भेदो वर्तते। एतावता सर्वथा भेदोऽपि नास्ति। यथा मृत्तिकां विहाय घटः स्थातुं नार्हति, तर्हि कोऽर्थः? कश्चन भेदः अस्ति, कश्चन अभेदोऽपि वर्तते। तर्हि इदानीं कस्याम् अवस्थायां भेदः, कस्याम् अवस्थायाम् अभेदः इति विचार्यमाणे व्यावहारिकावस्थायां भेदः, पारमार्थिकावस्थायाम् अभेदः इति चिन्त्यते। तद्वदत्र। धन्यवादः। अस्तु, तर्हि श्वः मिलामः। ॐ सहना भवतु, सहनौ भुनक्तु, सह वीर्यं करवावहै, तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते नमः।